शम्भवे नमः नमस्ते भगवन्ते सराय महादेवाय जगन्नाथाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमहादेवाय नमः नमो हिरण्यवाहवे सेनानीसान्तपतये नमो नमो वृक्षेभ्यो ऋषिकेभ्यो पशूनांपतये नमो नमः संजनाय पृथ्वीमतीपत्तीनांपतये नमो नमो बभृषायज्ञानांपतये नमो नमो हरिकेशायोमगिरिने पुष्टानांपतये नमो नमो भवसेते जगदांपतये नमो नमो रुद्राय क्षेत्रानांपतये नमो नमो स्तुताय हंचाय मनानांपतये नमो नमो रोहिताय क्षानांपतये नमो नमो पंचदेवाय नमो नमः भूतेवाय विष्णुदेवाय नमो चे घोषाय कंदगिरि पत्नीनांपतये नमो नमः कृष्णवीराय धावते सत्त्वानांपतये नमः नमः सहमानाय नित्यादिनागात्नानांपतये नमो नमः ककुभाय निषङ्गिने सेनानांपतये नमो नमः निषङ्गिने श्रीमते तस्कराणांपतये नमो नमः वञ्चते परिवञ्चते स्थायुनांपतये नमो नमः चेरवि परिकराय ज्ञानांपतये नमो नमः पुष्टिश्रेष्ठराय पुंचानांपतये नमः नमो नमः